देव ऋषि मनुष्य पितृ तर्पण में देवता नाम आवाहनम। ओम विश्वे देवास आगत शृणुताम इम गौ हवम एदं बर्हिर्निषेदत विश्वे देवाः शृणुतेम गौ हवम में जे अंतरिक्षे ज उपदयविष्ठा जे अग्निजिह्वा उतवा जजत्रा आसद्या अस्मिन् बर्हि किमादयद्वम् आगच्छन्तु महाभागा विश्वे देवा महाबलाः ये तर्पणे अत्र विहिताः सावधाना भवन्तु ते भवत्सु विश्वे देवान् आवाहयिष्ये। ऋषि आह्वान। ओम सप्त ऋषयः प्रतिहिताः शरीरे सप्त रक्षन्ति सदम प्रमादम् सप्तापः स्वपतो लोकमियुस्तत्र जाग्रतो असप्तजो सत्रसदो च देवो। पितृ ऋषि आह्वानम् पित्रावानमः। ओम उषन्तस्त्वानि धीमह्युषन्तः समिधीमहि उषन्नुषत आवह पितॄन् हविखे अत्तवे। प्रसेचनमः। ओम उदीरतामवर उत्परास उन्मध्यमाः पितरः सौम्यासः असुं जयुरव्रका ऋतज्ञास्ते नो अवन्तो पितरो हवेखु अंगिरसो नः पितरो न भगवा अथर्वाणो भृगवः सौम्यासः तेखां भयगं सुमतो जग्नियानामपि भद्रे सोमनसे श्याम आयन्तु नः पितरः सौम्या सोऽग्निवाताः पथेभिर्द देवयानेः अस्मिन् जग्ने स्वदया मदन्तो दिब्रुवन्तु ते वस्मान्न ऊर्ध्वं वहन्तिरमृतं घृतं पयः कीलालं परिश्रुतं स्वदास्थतर्पयत मे पितॄन् पितृभ्यः स्वदाइभ्यः स्वदा नमः पिता मयेभ्यः स्वदाइभ्यः स्वदा नमः प्रपितामहेभ्यः स्वदाइभ्यः स्वदा नमः अक्षन्नपितरो मीमदन्तपितरो तीत्रपान्तपितरः पितरः शून्धध्वम् जे चेह पितरो जे चनेहजा मश्च विद्मजा म ऊचन प्रविद्म त्वं वेत्थ जति ते जातवेदः स्वदा विर्जज्ञगौ सकृतं जुखस्व मधुवाता ऋतायते मधु अक्षरान्ति सिन्धवः मार्द्भिर्नः सन्त्वोखधीः मधुनक्तमुतो खसो मधुमत्पार्थिवगं रजः मधुद्यो रस्तु नः पिता मधुमानो वनस्पतिर्मधुमान् अस्तु सूर्यः मार्द्भिर्गावो भवन्तु नः ॐ त्रप्यध्वम् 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 इति प्रसेचनम्। नमो वः पितरो रसाय नमो वः पितरो शोषाय नमो वः पितरो जीवाय नमो वः पितरो स्वधाये नमो वः पितरो घोराय नमो वः पितरो मन्यवे
नमो व पितरो पितरो नमो वो ग्रहान्न पितरो दत्तसतो व पितरो द्वेक्ष्मे दद्व पितरो वास अदत्त।